भिक्षुश्च भिक्षुरूपश्च विपणो मृदुरव्ययः। महासेनो विशाखश्च षष्टिभागो गवाम् पतिः। वज्रहस्तश्च विष्कम्भी च मूस्तम्भन एव च। वृत्तावृत्तकरस्तालो मधुर्मधुकलोचनः। वाचस्पत्यो वाजसनो नित्यमाश्रमपूजितः। ब्रह्मचारी लोकचारी सर्वचारी विचारवित्। ईशान ईश्वरः कालो निशाचारी पिनाकवान्। निमित्तस्थो निमित्तम् च नन्दिर्नन्दकरो हरिः। नन्दीश्वरश्च नन्दी च नन्दनो नन्दिवर्धनः। भगहारी निहन्ता च कालो ब्रह्मा पितामहः। चतुर्मुखो महालिङ्गश्चारुलिङ्गस्तथैव च। लिङ्गाध्यक्षः सुराध्यक्षो योगाध्यक्षो युगावहः। बीजाध्यक्षो बीजकर्ता अध्यात्मानुगतो बलः। इतिहासः सकल्पश्च गौतमोऽथ निशाकरः। दम्भो ह्यदम्भो वैदम्भो वश्यो वशकरः कलिः। लोककर्ता पशुपतिर्महाकर्ता ह्यनौषधः। अक्षरम् परमम् ब्रह्म बलवच्छक्र एव च। नीतिर्ह्यनीतिः शुद्धात्मा शुद्धो मान्यो गतागतः। बहुप्रसादः सुस्वप्नो दर्पणोऽथ त्वमित्रजित्। वेदकारो मन्त्रकारो विद्वान् समरमर्दनः। महामेघनिवासी च महाघोरो वशीकरः। अग्निज्वालो महाज्वालो अतिधूम्रो हुतो हविः। वृषणः शङ्करो नित्यम् वर्चस्वी धूमकेतनः। नीलस्तथाङ्गलुब्धश्च शोभनो निरवग्रहः। स्वस्तिदः स्वस्ति भावश्च भागी भागकरो लघुः। उत्सङ्गश्च महाङ्गश्च महागर्भपरायणः। कृष्णवर्णः सुवर्णश्च इन्द्रियम् सर्वदेहिनाम्। महापादो महाहस्तो महाकायो महायशाः। महामूर्धा महामात्रो महानेत्रो निशालयः। महान्तको महाकर्णो महोष्मश्च महाहनुः। महानासो महाकम्बुर्महाग्रेवश्मशानभाक्। महावृक्षा महारस्को ह्यन्तरात्मा मृगालयः। लम्बनो लम्बितोष्ठश्च महामायः पयोनिधिः। महादन्तो महादंष्ट्रो महाजिह्वो महामुखः। महानखो महारोमा महाकेशो महाजटः। प्रसन्नश्च प्रसादश्च प्रत्ययोगिरिसाधनः। स्नेहनो स्नेहनश्चैव अजितश्च महामुनिः। वक्षाकारो वृक्षकेतुरनलो वायुवाहनः। गण्डली मेरुधामा च देवाधिपतिरेव च। अथर्वशीर्षः सामास्य ऋक्सहस्रामिते क्षणः। यजुःपादभुजो गुह्य प्रकाशो जङ्गमस्तथा। अमोघार्तः प्रसादश्च अभिगम्यः सुदर्शनः। उपकारः प्रियः सर्वः कनकः काञ्चनच्छविः। नाभिर्नन्दिकरो भावः पुष्करस्तफति स्थिरः। द्वादशस्त्रासनश्चाद्यो यज्ञो यज्ञसमाहितः। नक्तम् कलिश्च कालश्च मकरः कालपूजितः। सगणो गणकारश्च भूतवाहनसारथिः। भस्मशयो भस्मगोप्ता भस्मभूतस्तरुर्गणः। लोकपालस्तथा लोको महात्मा सर्वपूजितः। शुक्लस्त्रिशुक्लः सम्पन्नः शुचिर्भूतनिषेवितः। आश्रमस्थक्रियावस्थो विश्वकर्ममतिर्वरः। विशालशाखस्ताम्रोष्ठो ह्यम्बुजालः सुनिश्चलः। कपिलः कपिशः शुक्ल आयुश्चैव परोपरः। गन्धर्वो ह्यदितिस्तार्क्ष्यः सुविज्ञेयः सुशारदः। परश्वधायुधो देवो अनुकारी सुबान्धवः। तुम्बवेणो महाक्रोध ऊर्ध्वरेता जलेशयः। उग्रो वंशकरो वंशो वंशनादो ह्यनिन्दितः। सर्वाङ्गरोपो मायावी सुहृदो ह्यनिलो नलः। बन्धनो बन्धकर्ता च सुबन्धनविमोचनः। स यज्ञारिः स कामारिर्महादंष्ट्रो महायुधः। बहुधा निन्दितः शर्वः शङ्करः शङ्करोधनः। अमरेशो महादेवो विश्वदेवः सुरारिः। अहिर्बुद्ध्यो निलाभश्च चेकितानो हविस्तथा। अजैकपाच्च कापाली त्रिशङ्कुरजितः शिवः। धन्वन्तरिर्धूमकेतुस्कन्दो वैश्रवणस्तथा। धाता शक्रश्च विष्णुश्च मित्रस्त्वष्टा ध्रुवोधरः। प्रभावः सर्वगो वायुरर्यमा सवितारविः। उशङ्कुश्च विधाता च मान्धाता भूतभावनः। विभुर्वर्णविभावी च सर्वकामगुणावहः। पद्मनाभो महागर्भश्चन्द्रवक्त्रो निलोनलः। बलवांश्चोपशान्तश्च पुराणः पुण्यचुञ्चुरी। कुरुकर्ता कुरुवासी कुरुभूतो गुणौषधः। सर्वाशयो दर्भचारी सर्वेषाम् प्राणिनाम् पतिः। देवदेवः सुखासक्तः सदसत्सर्वरत्नवित्। कैलासगिरिवासी च हिमवद्गिरिसंश्रयः। कूलहारी कूलकर्ता बहुविद्यो बहुप्रदः। वणिजो वर्धके वृक्षो बकुलश्चन्दनश्छदः। सारग्रेवो महाजत्रुररोलश्च महौषधः। सिद्धार्थकारे सिद्धार्थश्छन्दो व्याकरणोत्तरः। सिंहनादः सिंहदंष्ट्रः सिंहगः सिंहवाहनः। प्रभावात्मा जगत्कालस्थालो लोकहितस्तरुः। सारङ्गो नवचक्राङ्घः केतुमाली सभावनः। भूतालयो भूतपतिरहोरात्रमनिन्दितः। वाहिता सर्वभूतानान्निलयश्च विभुर्भवः। अमोघः संयतो ह्यश्वो भोजनः प्राणधारणः। धृतिमान्मतिमान् दक्षः सत्कृतश्च युगाधिपः। गोपालिर्गोपतिर्ग्रामो गोचर्मवसनो हरिः। हिरण्यबाहुश्च तथा गुहापालः प्रवेशिनाम्। प्रकृष्टारिर्महाहर्षो जितकामो जितेन्द्रियः। गान्धारश्च सुवासश्च तपःसक्तो रतिर्नरः। महागेतो महानृत्यो ह्यप्सरो गणसेवितः। महाकेतुर्महाधातुर्नैकसानुचरश्चलः। अवेदनीय आदेशः सर्वगन्धसुखावहः। तोरणस्तारणो वातः परिधीपतिखेचरः। संयोगो वर्धनो वृद्धो अतिवृद्धो गुणाधिकः। नित्य आत्मसहायश्च देवासुरपतिः पतिः। युक्तश्च युक्तबाहुश्च देवो दिवि सुपर्वणः। आषाढश्च सुषाढश्च ध्रुवोऽथ हरिणो हरः। वपुरावर्तमानेभ्यो वसुश्रेष्ठो महापथः।